आसने विनियोगान्तासनमनस्यां परमात्मा देवता दैवी गायत्री छन्दः प्राणायामे विनियोगः ओम भूः भुवः ओम सुवः ओम महाञ्जनतमः ओम दशमं सूर्येण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मा भोज्योतिर्समृतं ब्रह्म भूर्भुवस्सुवरोम् गणादीं पूर्वमुच्चार्यवर्णादीं सदनन्तरं मनस्वारः परतरः तेन्द्रसितं दारेण रुद्धमेतत्तमस्वरूपं गकारपूर्वरूपमकारो मध्यं रूपमनुस्वारश्च अन्त्यरूपं बिन्दुरुद्धरूपं नादसन्धानं संहिता सतिः सैषा गणेशविद्यागणऋषि गायत्री छन्दः महागणाधिपतिदेवता ॐ गं गणपतये नमः महेरणाय चक्षसे यो पश्यवतमो रसस्तस्य भाजे तेनः औषधेरिव मातरः तस्मारङ्गमावो यस्य क्षयाय जन्मधा आपो जनयथा जनः उपचारिकस्नानं समर्पयामि उपचारिकस्नानान्तरे पयादि पञ्चामृतस्नानमहं करिष्ये प्रणमायोगं शितार्जतु शुक्रमसे ज्योतिरसे तेजोसि सवितोत्पन्ना त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वीयेन सन्तोषधीः मधुरक्तमुदोषधि मधुमत्पार्थिवगुम्रजः मधुर्जौरस्वः पितामदमान्नो वनस्पतिर्मधुमागुम्मः सूर्यः माध्वीर्गावो भवन्तरः स्वादुर्पवस्वदिव्याय जन्मने स्वादुरिन्द्राय सुखवेदुनाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम् अदाभ्यः इति पञ्चामृतस्नानं समर्पयामि पंचामृतस्नानान्तरे फलोदकस्नानमहं करिष्ये पुष्पायाश्च पुष्पिनेः बृहस्पतिप्रसूतास्तानो मुच्यन्तो महसः इति फलोदकस्नानं समर्पयामि फलोदकस्नानान्तरे पुनः शुद्धोदकस्नानमहं करिष्ये ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो दिशमे नमः नमस्ते अस्तु धन्वने बाहुभ्यां तते नमः यात इषु शिवतमा शिवं बभूवते तनुः शिवाचरव्या यातमदया नो रुद्रमणया याते रुद्रशिवा तनोरघोरा पापकाशिनीं तया नस्तनुवाशन्तमया गिरिशन्ताभिजाकशिनीः यामिषं गिरिशन्तहस्ते विवर्षस्तवे शिवाङ्गिरित्ततां कुरु माहि पुंसीः पुरुषं जगतो शिवेन वचसा त्वा गिरिशाच्छा वधामसि यथा न सर्वमिज्जगदेक्ष्मं सुमना असत्वम् अर्झवोजति भक्ता प्रथमो दैत्यो भिषवो अहीकुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौभ्यस्ताम्रो अरुणोतमभृत्सु मङ्गलः ते चेमागुं रुद्राभितो दिक्षुश्रिता सहस्रशोभैशागुं हेडयीमहे असौभ्योपसर्पतनीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्नुदहाद्यः उदैनं दृष्ट्वा भूतान्ति दृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य त्वालोकं तेभ्यो करं नमः प्रमुञ्च धन्वनस्वभयोराग्नियोर्याम्याश्च ते हस्त इषमपराता भगवोप अवदत्वधनुस्तवं सहस्राक्षशते शुधे निषेधिशिर्यानां मुखा शिवो न स्वमना भवा विद्यं धनुः कपद्धिनो विशल्यो बाणवातुम् उत अनेशन्नस्येषव आभुरस्य निशङ्कतिः याते हेतिर्मेषुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वदस्तमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानादताय दृष्टवे उभाभ्यां ते नमो बाहुभ्यां तव तन्मने परिते धन्मनो हेतिरस्मान् बृहत् विश्वतः अथो येषुदिस्तबाले अस्मन्निदेहितम् ओम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पदये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पदये नमो नमो हरिकेशायोपवीतिने पुष्टानां पदये नमो नमो भवस्य हेच्छे जगदां पदये नमो नमो रुद्राय जताग्नेक्षेत्राणां पदये नमो नमः सूताय हच्चाय वनानां पदये नमो नमः रोहितायस्थपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पदये नमो नमो भुवन्तजे वारिवस्कुताय औषधीनां पदये नमो नमः उच्चैर्घोषाय क्रन्दजते पत्तीनां पदये नमो नमः कृष्णभीताय दावते सत्त्वनां पदये नमः
नमः सहमानायिनि व्याधिना व्याधिनीनां वदये नमो नमः ककुभायनि शङ्किने स्तेनानां वदये नमो नमो निशङ्किने शुतिमदेस्कराणां वदये नमो नमो वञ्चते परिवञ्चते स्थायूनां वदये नमो नमो निचेरवे परिचरायारण्यानां वदये नमो नमः श्रुकाविभ्यो जिगागं सद्भ्योमुष्टतां वदये नमो नमो सिमध्यो नक्तं चिरुद्यपुंतानां वदये नमो नमः उष्णीशिने गिरिचराय कुरुञ्चानां वदये नमो नमः विषुमध्योदन भाविद्भ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिधानेभ्यश्च वो नमो नमः आयुच्छद्भ्यो विशुद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविद्यन्तीभ्यश्च वो नमो नमः उगनाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमः वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्यः क्षुल्लकेभ्यश्च वो नमो नमः रतिभ्यो रतेभ्यश्च वो नमो नमः रतेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रभ्यशृङ्गहीतृभ्यश्च वो नमो नमस्तक्षभ्योऽर्धकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृभ्यो नन्वकृभ्यश्च वो नमो नमो मृगयुभ्यश्च वो नमो नमः श्वाभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय शितिकण्ठाय च नमः कपर्दिने च वृद्धकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविष्टाय च नमो मीरुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च समृद्ध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः श्रोत्रादीभ्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो जघन्याय च बुद्धियाय च नमः सोभ्याय च परिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च शुरथाय च नमः शूराय च अवभिन्दते च नमो वर्मिने च वरोधिने च नमो बिल्बिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्टवे च प्रमुषाय च नमो दूताय च प्रहिताय च नमो निशङ्किने च शुतिमते च नमः तीक्ष्णे च वे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः शुच्याय च पच्चाय च मक्काच्याय च नीप्याय च नमः सूच्याय सरस्याय च नमो नाट्याय च वैशञ्चाय च नमः कोप्याय च वच्याय च नमो वर्षाय च नमो मेघ्याय च विद्युच्चाय च नमः ईद्रियाय च जप्याय च नमो वाच्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः स्वरोम हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवदाय च दूनेवदाय च नमो हन्ते च हनीयसे च नमो वृक्षेभ्यो ऋकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च नमस्तीर्चाय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च नाट्याय च नमः शिष्पाय च फेन्याय च नमः सिगच्छाय च प्रवाख्याय च नमः हिरण्याय च प्रवच्चाय च नमः किकुंशिलाय च क्षेनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गुप्त्याय च नमः स्तल्प्याय च गेक्ष्याय च नमः काट्याय च कक्वरिष्ठाय च नमो हृदयाय च निवेशपाय च नमः पाकंसव्याय च लेस्याय च नमः शुष्काय च हरित्याय च नमो लोप्याय च चोलप्याय च नमो ऊर्म्याय च सूर्म्याय च नमो पर्ण्याय च पर्णचित्याय च नमो बकुरमानाय च भिक्खते च नमः खिदते च प्रखिदते च नमो वक्किर्केभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्घतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धतस्पदे दरिद्रन्नीललोहितां येषां पुरुषाणां येषां पशूनामाभेर्मा रोमो येषां किञ्चनामवतु या ते रुद्रशिवा तनो शिवा विश्वाह भेजति शिवा रुद्रस्य भेजति तया नो जीवसे इमागं रुद्राय तपसे कवर्धिने क्षयद्वीराय
चतुष्पदे विष्णुमुक्तं गामे अस्मिन् अनाद्रुं उडानो रुद्रोदनो मयस्कुदिक्षेद्वीराय नमसा विधेमते यष्टं जयोष्टमनुरायते पिता तस्यामतं रुद्रप्रणीतो मानो महान्तमुतमानो अफलं मानो क्षन्तमुतमानो क्षितं मानो मदे पितरं मोद मातरं प्रिया मानस्तन्वो रुद्रदेदिशः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु दीदिशः वीरान् मानो रुद्रभामितो वज्रभिष्मन्तो नमसा विधेमते आरात्ते गोभ्रमदपूरुषज्ञे क्षेद्वीराय नमस्मेते अस्तु रक्षाचनो च देव परोक्षता च नश्चर्म यच्चद्विवर्हाः स्तुभेषु तङ्कर्तसतं विवानं मृगं न भीमोपहन्तमुग्रं मृडाचरित्रे तस्तवाने अन्यन्तो अस्मिन्युपन्तु सेनाः हरिणो रुद्रस्य हेतर्गुणन्तपरद्वेषस्य दुर्मतिलखायोः अवस्थिरामवद्धनुस्वमीवस्तोकाय तनयाय मुनिया मेढुष्टम शिवतम शिवो न सुमना भव परमे वृक्ष आयुधं निधाय कृत्तिं वसानाचर पिनाकं विप्रदागहि विगृध विलोकित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेत योनिमस्मन्योपन्तदाः सहस्रान् सहस्रदा बाहुस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्रान् सहस्रशो ये रुद्रादि भूम्यां तेषां सहस्रयोजनेव धन्वा तन्मसे अस्मिन् मनश्चर्वे भवादि नीलग्रीवाशितिकण्ठा शर्वाधक्षमाचराः नीलग्रीवाशितिकण्ठा दिवकं रुद्रापश्चिताः ये वृक्षेषु तस्मिन् जला नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कवर्तिनः य अन्येषु विमुच्यन्ति पात्रेषु भूतोजनानो ये पथाम्पतिरक्षे ऐलमृदाय कृतः ये तीर्थानि प्रचलन्ति शृगावन्तो निषङ्गिनः य एतावन्तश्च भूयागं सस्य दिशो रुद्रावितस्थिरे तेषागं सहस्रयोजनेव धन्वा जन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे दिव्येषामन्नं वातो वृषंशमस्तेभ्यो दश प्राचीर्दश दक्षिणादश प्रदेशीर्दशोदेशीर्दशोर्वास्तेभ्यो नमस्ते नोमणे कृते दृष्टो इष्टनो द्वेष्टितं भोजभ्ये ददामि त्रयम्बकं विजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् वृक्षो वृक्षीयमामृतादु यो रुद्रो अग्नौ यो अप्सुयो ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु एते सहस्रमयितं पाशां मृत्योर्मृच्छाय हन्तवे तान् यज्ञस्य मायया सर्वान् यजामहे मृच्छभे स्वाहा प्राणानां गन्धर्वरुद्रोमाभिशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो चिंताच मे धत्ताच मे क्षेमश्च मे दृश्च मे विश्वंच मे महश्च मे संविच्च मे ज्ञात्रंच मे सूक्च मे प्रसूक्च मे सीरंच मे लयश्च मृतंच मे अमृतंच मे एक्ष्मंच मे नामयश्च मे जीवातुश्च मे दीर्घायुष्च मे नमितंच मे भयंच मे सुगंच मे जीवंच मे सूषाच मे सुदिनंच मे ऊर्च मे सुनुताच मे वैश्च मे रसच्च मे सुदंच मे सविच मे सतिच्च मे मुष्ट मे कृष्ट मे सपीदिष्ट मे कृष्ट मे ज्येष्ठंच वाद्भिद्वंच मे रेष्ट मे रायश्च मे पुष्टंच मे पुष्टिच मे भूत मे प्रमुच मे भौच मे भूजश्च मे पूर्णंच मे पूर्णतरंच मे क्षितिश्च मे कूजवाश्च मे नंच मे नुष्ट मे विहजश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे वसुराश्च मे प्रियंगवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्माच मे मृत्तिकाच मे गरिजश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यंच मे युष्ट मे शीशंच मे त्रिपुश्च मे श्यामंच मे लोहंच मे अग्निश्च मापश्च मे विरुधश्च मे औषधयश्च मे कृष्णपच्चंच मे ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्ताम् वित्तंच मे वित्तिश्च मे भूतंच मे भूतिश्च मे वच्च मे वतिश्च मे कर्मच मे शक्तिश्च मे अर्धश्च मे यमश्च मे तिश्च मे गतिश्च मे अग्निश्च मे इंद्रश्च मे सोमश्च मे इंद्रश्च मे सविता च मे इंद्रश्च मे सरस्वती च मे इंद्रश्च मे पूषा च मे इंद्रश्च मे बृहस्पतिश्च मे इंद्रश्च मे मित्रश्च मे इंद्रश्च मे वरुणश्च मे इंद्रश्च मे त्वष्टा च मे इंद्रश्च मे धाता च मे इंद्रश्च मे अश्विनौ च मे इंद्रश्च मे मरुतश्च मे इंद्रश्च मे विश्वे च मे देवा इंद्रश्च मे पृथिवी च मे इंद्रश्च मे अंतरिक्षं च मे इंद्रश्च मे ज्यौश्च मे इंद्रश्च मे दिशश्च मे इंद्रश्च मे मूर्धा च मे इंद्रश्च मे प्रजापतिश्च मे इंद्रश्च मे अगुंशुश्च मे रश्मिश्च मे दाभ्यश्च मे अधिपतिश्च मुपागुंशुश्च मे अंतर्यामश्च मे इंद्रवायवश्च मे मैत्रावरणश्च मे अश्विनश्च मे प्रतिपस्तारश्च मे शुक्रश्च मे मंथी च मे आग्रयनश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मृतग्रहाश्च मे दिक्राच्याश्च मे इंद्राग्रश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे माहेन्द्रश्च मादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्टश्च मे पात्यवतश्च मे हार्योजनश्च मे
इद्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्टियाश्च मे सुजश्च मे चमसाश्च मे ग्रावानश्च मे सर्वश्च मे प्रवाश्च मे ऋषमने च मे द्रोणकलशश्च मे वायुव्याञ्च मे भूतभृश्च मा धवनीयश्च माग्नेन्द्रञ्च मे हविद्दानञ्च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे वजदाश्च मे बुभृतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे दिश्च मे दिश्च मे ज्योश्च मे चक्वरीरङ्गुलयोधिश्च मे यज्ञेन कल्पन्तां वृश्च मे सामच मे सोमश्च मे जुश्च मे दीक्षा च मे तपश्च मृतश्च मे व्रतञ्च मे होरात्रयोः दृष्ट्या बृहद्रन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रैविश्च मे त्रैवी च मे दिच्चवाच्च मे चौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे त्रियवाच्च मे त्रियोगी च मे वस्तवाच्च मे पष्टौही च उक्षा च मे वशा च वृषभश्च मे वेहश्च मे नट्वाञ्च मे धेनुश्च मायुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदशतम एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे सहस्रचत्वारिंशश्च मे वाजश्च प्रसवश्चापिजश्च चतुष्टसुपश्च मूर्धा च उष्णयश्चाञ्चायनश्चाञ्जश्च भौमनश्च भुवनाधिपतिश्च इरा देवभूर्मनुर्यज्ञनेर्बृहस्पतिरुक्ता पदानि शगुंसिषद्विश्वे देवासु उक्तवाचः पृथिवीमातर्मामायिकं श्रीर्मधुमनिष्ये मधुजनिष्ये मधुभक्षा मधुपतिश्च मधुपतिं देवेभ्यो वाचमुच्चासकं वेदो ममावह तां मावह जातवेदो लक्ष्मीर्मनपगामिनीं यस्यां हिरण्यं मेहिनन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमज्जामस्तिनाथं प्रबोधिनीं श्रियं देवी वक्वजे श्रीर्मा देवीर्दिशतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं दृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिहोपक्वजे श्रियं चन्द्रां प्रभासामिषा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां दां पद्मिनीं शरणमहं प्रपच्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोदविल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च भाक्ष्या लक्ष्मीः उपैतुमान् देवसखः कीर्तिश्च मननासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुद्धिभासामरान् ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमुद्धिं च सर्वान् निर्वद मे गृहात् गन्धद्वारान्तरादर्शानुच्चपुष्टाङ्करीषिणीं ईश्वरीं सर्वभूतानां त्वामिहोपक्वजे श्रियं श्रीर्मे भजतो अलक्ष्मीर्मे नश्यतो मनसः काममापोतिं वाचः सत्यमशीमहि पशूनागं रूपमन्नस्य मयि श्रीः श्रेतामिषा कर्धमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीं आपः सुजन्तु स्निग्धानि चिक्लीतमसमे गृहे निजदेवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यःकरणीं यष्टिं सूर्यमालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीर्मनपगामिनीं यस्यां हिरण्यं विन्ध्येयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमज्जामस्तिनाथः प्रबोधिनीं श्रियं देवी उपक्वजे श्रीर्मा देवीर्विशदां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं दृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिहोपक्वजे श्रियं चन्द्रां प्रभासामिषसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपच्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोदविल्वः तस्य फलानि तपसां दन्तु मायान्तरायाश्च भाक्ष्या लक्ष्मीः उपैतुमान् देवसखः कीर्तिश्च मननासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुद्धिभासामरान् ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमुद्धिं च सर्वान् निर्वद मे गृहात्
गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां त्वामिवोपक्वजे श्रियं श्रीर्मे भजतो अलक्ष्मीर्मे नश्यतो मनसः काममागोतिं वाचः सत्यमशीमहि पशूनागं रूपमन्नश्च मयि श्रीः श्रेताम्यशः अर्धमेन प्रजा भूता मयि सम्भवकर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लीतमसि मे गृहे निज देवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यःकरणीं ज्येष्ठीं सोनां सूर्यमालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीर्मरपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्धेयं पुरुषानहं यशुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियः पञ्चदशश्चञ्च श्रीकामः सततं जपेत् आनन्दः कर्दमश्चैव चिक्लीत इति विश्रुताः ऋषयस्ते त्रयः पुत्राः स्वयं श्रीदेवी देवताः पद्मासने पद्मभूरु पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायि च गोदायि दरदायि महाधने धनं मे शुतां देवीं सर्वकाम्यार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्तश्वाजा विगोरतं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीर्मुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वर्णं धनमस्तुते वैनतेय सोमं पिबतु पुत्रः सोमं धनस्य सोमिनो मक्ष्यं ददातु सोमिनी न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु ते विभावरिणवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजन्यमद्ब्रह्मद्विषोदिहीं लक्ष्मीं क्षीरसमुद्रायतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षरद्वैभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीर्सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्चावृत्तपदं सर्वदा वाराङ्कुशोपाशमधीतिमुद्रां करे वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते सप्तमृतुनापरन्तो धीरा मनसा वाचमक्कतः अत्रा सखाय सख्यानि जायते भद्रेशां लक्ष्मीर्निहितादिवाजीं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवतीं धीनामवित्रियवतु गौरीर्विमाय सलिलानि दक्षत्येकपदी द्विपदी सा चतुष्पदीम् अष्टापदि नवपदि बभूवशी सहस्राक्षरपरमे व्योमन् महादेव्ये च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ परादियतो यः सनः परिषदति दुर्गानि विश्वानामेव सिन्धुं दरिताच्चग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रवच्छे। पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वा पूष्य पृथ्वी बहुलान उर्वी भुमातोकाय तनयाय शम्योः विश्वानि नो दुर्गः जातवेद सिन्धुं नामादुरितातिपर्षिम् अग्ने त्रिमन्मनसा गृणानोऽस्माकं बोध्यविदातनूनां कृतनादितपुं सहमानमुग्रमग्निं हुवेम परमा सदस्तादु तनः परिषदुर्गानि विश्वाक्षामद्देवोरिताच्चग्निः रत्नोषिकमीढ्योद्भरेषु तनाश्च होतानव्यष्टसत्सि स्वाञ्चाग्ने तनुपं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयजोचिक्तं तवेन्द्रविष्णोरो सञ्चलेम नागस्य पृष्ठमं वसानो वैष्णवीं लोकैकमादिजन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तमनो प्रचोदयात्।
మంగళమమ్మా ఓ లోకమాత గంగాధరానాని కరుణించరావా కాపాడరావా మంగళమమ్మా ఓ లోకమాత కృతయుగమున రేణుక సతి వైతివి త్రేతయుగముననే సీతా వైతివి కృతయుగమున రేణుక సతి వైతివి త్రేతయుగముననే సీతా వైతివి ద్వాపరమందున ద్రౌపది యందున ద్వాపరమందున ద్రౌపది యందున ఓ కలియుగమున కన్యకాంబ మాత మంగళమమ్మా ఓ లోకమాత महालक्ष्मी महारुद्रेणी महाकालदेवी देव्यै नमो नमः महामङ्गलनिराञ्जनदेवीं सुन्दरशय्यामीम् ॐ धाता पुरस्ताश्च पुदाजहार चक्रप्रविद्वान् प्रदिशश्च दस्रः तवेवं विद्वान् भवति नान्यः पन्थं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वन्नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवतीं पतिं विश्वस्यात्मेश्वरं रश्मयस्तस्य सन्ततां संतापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वक्षिकानियोद्भाव्यवस्थितः नीलतो यदमध्यस्ताज्जुल्लेके भभास्वरा नीवारशूकमत्तन्वी पीताभास्वत्यनोपमा पुरोहितं यज्ञस्य देवभृत्विजम् ओतारं रत्नदातमं इषेत्वोर्जेत्वा वायवस्तो देवो वत्सविदः प्रार्पयतु श्रेष्ठतमाय कर्मणे अग्नाया हि भीतये कृणानो हव्यदातये निहोता सत्सि बर्हिषि शन्नो देवीरविष्टयावो भवन्तु भीतये शय्योरविश्रमन्तु नः ॐ स्वस्ति श्रीलङ्कीर्तये त्रेता एव देवता प्रीणादीं पर्यात्यानन्तरायाय सर्वस्तोमोतरात्रमुत्तमर्भवति सर्वस्यात्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति श्रीमन्महादेवता सम्पूर्ण अनुग्रह कृपा कटाक्ष सिद्धिरस्तु वेदोक्त परिपूर्ण आयुष्याभिवृद्धिरस्तु निरन्तरं धर्मसिद्धिरस्तु जगन्माता कृपा कटाक्ष सिद्धिरस्तु
శ్రీగురుభ్యో నమః. మహాగణాధిపతయే నమః. శ్రీ సరస్వత్యై నమః. ఓం హ్రీంకారాసనగర్భితాం అనలశికాం సౌక్లీంకలాం బిభ్రతీం సౌవర్ణాంబరధారిణీం వరసదౌతాం త్రినేత్రోజ్వలాం వందే పుస్తకపాశమంకుటధరాం సృగ్భూషితాముజ్వలాం తుభాంగౌరీం త్రిపురాత్పరకలాం శ్రీచక్రసంచారిణీం. శ్రీ ఉజ్జయిని మహంకాళి దేవాలయము పాత మల్కాజ్గిరి గ్రామంలో వెలిసి ఉన్నటువంటి శ్రీ ఉజ్జయిని మహంకాళి అమ్మవారు దాదాపుగా 100 సంవత్సరాల పైబడి ఈ యొక్క అమ్మవారి వెలిసి ఉంది. ప్రతినిత్యం కూడా విశేషమైనటువంటి అభిషేకములు కుంకుమార్చనలు జరుపుకుంటూ ఉన్నాము. ఈ యొక్క అమ్మవారి దేవాలయము నూతనంగా నిర్మింపబడి 23 సంవత్సరాలు గావింపబడుతుంది. ఈ 23 సంవత్సరాలుగా అమ్మవారికి ప్రతి సంవత్సరము జ్యేష్ఠమాసంలో బహుళంలో వచ్చేటువంటి తదియ రోజు ఈ యొక్క అమ్మవారి వార్షికోత్సవము అంగరంగ వైభవపేతంగా జరుపుకోబడుతుంది. ఉదయం 5 గంటలకు అమ్మవారికి విశేషమైనటువంటి అభిషేకము, తదనంతరం సుహాసునుల చేత ముత్తైదుల చేత లక్ష కుంకుమార్చన కార్యక్రమము, తదుపరి ముఖ్యదేవతా కలశస్థాపన, గణపతి పూజ, పుణ్యాహవాచన, నవగ్రహ ఆరాధన, వాస్తుమండల ఆరాధన, తదుపరి లక్ష్మీ గణపతి హవనము, వాస్తు హవనము, ముఖ్యదేవత హవనమైనటువంటి యొక్క అమ్మవారి దుర్గా హోమము చేయడం జరుగుతుంది. ఈ యొక్క కార్యక్రమంలో భక్తులు ఉదయం నుంచే అధిక సంఖ్యలో పాల్గొని ఆ యొక్క అమ్మవారి కృపకు పాత్రులవుతున్నారు. భక్తులు ఎవరైతే ప్రతినిత్యము వాళ్ళు మనస్సాక్షిగా వాళ్ళ మనసులో ఉన్నటువంటి నిర్మలమైనటువంటి కోరికలు కోరుకుంటే తప్పకుండా వారి కోరికలు నెరవేరుతాయని ప్రతీతి. అమ్మవారికి ప్రతి మంగళవారము శుక్రవారము విశేషమైనటువంటి అభిషేకములు, ప్రతినిత్యం కూడా కుంకుమార్చనలు జరుపుకుంటూ ఉన్నాము. ఈ ఆషాఢ మాసంలో జరపబడేటువంటి ఈ యొక్క బోనాలు మనకు అత్యంత వైభవపేతంగా జరుపుకుంటున్నాం. మనకు గోల్కొండ తర్వాత వచ్చేటువంటి సికింద్రాబాద్ నవరాత్రుల తర్వాత మన దగ్గర జరపబడేటువంటి ఈ యొక్క విశేషమైనటువంటి నవరాత్రులు ఈ సంవత్సరంకు గాను మనము ఈ యొక్క బోనాల పండుగను 6వ తేదీ నుండి ఈ యొక్క బోనాల పండుగకు సంబంధించినటువంటి పక్షం రోజుల పాటు ఈ యొక్క పండుగను జరుపుకుంటున్నాం. 20వ తేదీ నాడు బోనాల పండుగ, 21వ తేదీ నాడు రంగమెక్కుట అనేటువంటి ఈ యొక్క కార్యక్రమాలు మనము జరుపుకోవడానికి నిర్ణయించడం జరిగింది. కాబట్టి ఈ యొక్క కార్యక్రమంలో భక్తులు అధిక సంఖ్యలో పాల్గొని ఆ యొక్క అమ్మవారి కృపకు పాత్రులు కాగలరని కోరుతున్నాం. సర్వే జనా సుఖినో భవంతు. శ్రీమాత్రే నమః.